श्री गुरुभ्यो नमः। श्री सौंदर्य लहरी। हर क्रोधज्वाला वलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसंघो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमा प्रविशधिवनाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लुमजुषो नमुन्मूर्तेर्नारी तिलकशनकैस्तृट्यवहिव चिरं ते मध्यस्त्या त्रुटिततटिनीतीरतरुणा समावास्थां स्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्यद्विद्या थटघटितकूर्पासभिदुरौ कषन्तौ दौर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवली वल्लिभिरिव गरत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषा वसुमतीं नितम्बाक् प्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शृण्णान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिघ्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते दशशरफलः पादयुगली नखाग्रच्छाद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनां मूर्धानो ददति तव यो शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पातः पशुपतिजटाचूटतटिनी ययोर्लक्ष्या लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं भ्रौमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयात्यन्त्यन्तं यदभिहननाय स्मृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे वृषा कृत्वा गोत्र स्खलनमथ वैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटित्क्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समहिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किं पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादायान्यस्थं दृशदिदयमानेन मनसा नखैर्नाकस्त्रीणां कनकमलसङ्कोचशशिभिः तरूणां दिव्यानाम् असतहिवते चण्डिचरणं
फलानि स्वस्थेभ्यः किसलयकराग्रेण ददताम् हरिद्रेभ्यो भद्रां श्रियमनिशमन्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुबघे यातु चरणे निमज्जन्मज्जीवः करणचरणश्चरणताम् पदन्यासक्रीडा परिचयविवारब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता छलादा चक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रहिण हरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनराकारुणतया शरीरे शृङ्गारो रसहिव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे वृषं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणां कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं मृत्युकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुनमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तथा ह्येत्ये नीताः शतमखमुखाः सिद्धिमतुलां तव द्वारोपान्त स्थितिभिरनिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्यः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सदे नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रैणगृहिणीमागमविधो हरेः पत्नीं पद्मां अरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं रमयसि परब्रह्ममहिषीं कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्या मुक्तानाम् अपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव शपितपशुपाशौ व्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरघ्यरचनां स्वकीयैरम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं तव जननि वाचां स्तुतिरियम् इति सौन्दर्यलहरी संपूर्णं ಧನ್ಯವಾದಗಳು.